सतहस्तासो अस्य त्रिधावद्वृषभोरुरवीति महो देवो मर्त्याम् आविवेश। ओम गुरुवासवा शतमंगलनाम्ने वैश्वानराय नमः। ध्यायामि गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। दक्षिणतो ब्रह्मासनमित्यारभ्य कुशकन्निकाङ्कुर्यात्। ओम दक्षिणतो ब्रह्मासनम् उत्तरतः प्रणीतासनम् तदुत्तरे द्वितीयमासनम् वायव्यां तृतीयमासनम् दक्षिणे तत्र ब्रह्मोपवेशनम् ब्रह्मापूजनम्। ओम ब्रह्मदत्तानं प्रथमं पुरस्ताद्विसीमतः सूर्योभ्येन आवह। ओम गुरुर्वा स्वः अष्टशक्तिसहिताय ब्रह्मणे नमः। आवाहयामि गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। प्रार्थयेत् यावत् कर्म समाप्यते। તમારા જે કુંડના જે બ્રહ્મા હોય એમને પ્રાર્થના ડાયરેક્ટ કરો અને તમે બ્રહ્મા તરીકે પુષ્કંડિકા કરવા બેઠા હોય તો પેલા તમને કરે यावत् कर्म समाप्यते तावत् त्वं ब्रह्मा भवो भवामि इति प्रतिवचनं। ब्रह्मानुज्ञातः प्रणीता प्रणयनं भो ब्रह्मणपः प्रणेक्ष्यामि। ओम प्रणय इति ब्रह्मानुज्ञातः वामकरेण प्रणीतां संगृह्य दक्षिणकरेण स्वात्माभिमुखं जलं प्रपूर्य भूमौ वायव्यासने निधाय अनामिकया जलमालभ्य उत्तरतोऽग्नेः स्थापयेत् बर्हि प्रदक्षिणमग्नेः परिस्तरणम्। परिस्तरण में टच कर दो अथवा हस्तस्येतदधावृत्तिः प्रणीतोदकस्पर्शः। अर्थवत्पात्रासादनं पवित्रच्छेदनादर्भास्त्रयः पवित्रे द्वे प्रोक्षणी पात्रमाद्यस्थाली सम्मार्जनकुशाः पञ्च उपयमनकुशाः सप्त समिधस्तिस्रः स्तुवः सृक् आज्यं तण्डुलाः पूर्णपात्रं दक्षिणावरो वा अन्यानि होमोपयुक्तानि प्रधानद्रव्यसहितानि। प्रधान द्रव्य पण मुकेलू छे त्या वंदन करवा मात्र प्रधान द्रव्य सहितानि हविर्द्रव्याणि पवित्र प्रधान द्रव्य सहितानि हविर्द्रव्याणि पवित्रच्छेदनैः पवित्रीकरणं द्वयोः पवित्रयोः उपरि उदकग्रं पवित्रत्रयं निधाय द्वयोर्मूलेन द्वौ कुशौ प्रदक्षिणीकृत्य त्रयाणां मूलाग्राणि चैकीकृत्य नखैरस्पृशन् प्रादेशमात्रे अनामिकाङ्गुष्ठेन छेदयेत्। द्वे ग्राह्येत् त्रीण्यन्यच्चोत्तरतः क्षिपेत् प्रोक्षणी संस्कारः। प्रोक्षणी पात्रे सपवित्रहस्तेन त्रिः प्रणीतोदकमासिच्य आचारात् पात्रान्तरेण अन्यज्जलं प्रपूर्य भूमौ द्वितीयासने निधाय वामकरे पवित्राग्रे दक्षिणे पवित्रयोर्मूले धृत्वा मध्यतः पवित्राभ्यां त्रिरुत्पवनम् प्रोक्षणीनां सव्यहस्ते करणम् दक्षिणहस्तमुत्तानं कृत्वा मध्यमानामिकाङ्गुल्योः मध्यपर्वाभ्यामपामुदिङ्गनं त्रिवारम् प्रणीतास्थाद्भिरद्भिः प्रोक्षणीस्थामपां प्रोक्षणम्। प्रोक्षण्युदकेन आज्यस्थाल्याः प्रोक्षणं गरुस्थाल्याः प्रोक्षणं सम्मार्जनकुशानां प्रोक्षणम् उपयमनकुशानां प्रोक्षणं समिधां प्रोक्षणं स्रुवस्य प्रोक्षणं सृचः प्रोक्षणमाज्यस्य प्रोक्षणं तण्डुलानां प्रोक्षणं पूर्णपात्रस्य प्रोक्षणम् अन्यहोमोपयुक्तानां प्रधानद्रव्यसहितानां हविर्द्रव्याणां प्रोक्षणमसञ्चरे प्रणीताग्न्योर्मध्ये द्वितीयासनसहितं प्रोक्षणीर्निधानं पवित्रे प्रोक्षण्यां निधाय आज्यस्थाल्यामाज्यनिर्वापः दक्षिणतः ब्रह्मणा आज्याधिश्रयणम्।
ज्वलदुल्मुखेन पर्यग्निकरणम् ईशानकोणादारभ्य ईशानकोणपर्यन्तं वा नैऋत्यकोणादारभ्य नैऋत्यकोणपर्यन्तं पर्यग्निकरणम् हस्तस्य इतरथा वृत्तिः प्रणीतोदकस्पर्शः अधिश्रितये आज्यस्य श्रुक्श्रुवयोः प्रतपनम् अधोमुखं त्रिवारं तापयेत् श्रुक्श्रुवस्य प्रतपनं सम्मार्जनकुशैः सम्मार्जनमग्रैरग्रं मूलैर्मूलं प्रणीतोदकेन पवित्राभ्यामभ्युक्षणं पवित्रे पुनः प्रणीतायां प्रोक्षण्यां निधाय पुनः प्रतपनं त्रिवारम् स्वदक्षिणदेशे निधानम् आज्यमुद्वास्य गरम तपेली बहु है तो सावधानी पूर्वक लेजो आज्यमुद्वास्य पवित्राभ्यां त्रिऋतूय आज्यमुद्वास्य आज्योद्वासनम् आज्यावेक्षणम् पवित्राभ्याम् अपद्रव्य निरसनम् उभाभ्याम् हस्ताभ्याम् त्रिवारम् आज्योत्पवनम् ताभ्यामेव आज्यलिप्ताभ्याम् पवित्राभ्याम् प्रोक्षण्याः प्रत्युत्पवनम् पवित्रे प्रोक्षण्यां निधाय इति उपयमनकुशानादाय घीवाड़ी करो संविधाने घृताक्तास्तिस्रः बन्ने बाजूથી કરજો આગળ ને પાછળ घृताक्तास्तिस्रः समिधोभ्यादाय पधराओ इष्टं समिधोभ्यादाय प्रोक्षन्निदकशेषेण सपवित्र हस्तेन अग्नेरीशानकोणादारभ्य ईशानकोणपर्यन्तं प्रदक्षिणवद पर्युक्षणं हस्तस्य इतरथा वृत्तिः पवित्रयोः प्रणीतासु निधानं दक्षिणज्ञानवाच्य जे ब्रह्मा बनेला होय ते गर्भनो स्पर्श करवा आवे जो ब्रह्माजी कुशकंडिका કરી રહ્યા હોય તો આચાર્ય સ્પર્શ કરવા આવે એ રીતે ક્રિયા આપ સુગ્ન છો એટલે ચિંતા નથી અને પ્રકોષ્ઠની જે જગ્યા છે તે જમણા હાથની અંદર આપણે નાડાછડી બાંધીએ ને તે જગ્યા અને કોણી આ બેની વચ્ચેનો જે ભાગ છે ને તે પ્રકોષ્ઠ છે ત્યાં ટચ કરો દાબનો ઉપયમન કુશાનાદાય दक्षिण बोले ओम मनसा प्रजापतिं ध्यात्वा स्वाहा इदं नमः ओम इंद्राय स्वाहा इदमिंद्राय नमः ओम अग्नये स्वाहा इदमग्नये नमः ओम सोमाय स्वाहा इदं सोमाय नमः अग्निनारायणनी અને બ્રહ્માજીની પંચોપચાર પૂજા કરી રહ્યા છે दिवासळीनी पेटी आपनी समीपમાં છે ઉપલબ્ધ છે ધૂપ દીપ પ્રજ્વલિત કરો સૌપ્રથમ ધૂપ દીપ કરી દો પછી પૂજા કરીએ સાથે अगरबत्ती नो कठिन लागे ने तो एकाद जग्याए થઈ ગઈ હશે તો બધું સુવાસ આવી જશે કોઈ ચિંતાનો વિષય નથી દીપ કર દેજો દીવો કર દો બેટા બેટા ની સર દીવો કર દો
गंध पुष्प लईने अग्निनारायण ने ब्रह्माजी ने अर्पण करिए। ओम धायष्ट्वा प्रजदैरवद्वसितग्रीवश्चावेर्यग्रौदश्चमसैः शल्मविभृद्या एकस्य रात्यो वृकावट्यश्चतुर्भिरेदगन् ब्रह्मा कृष्णश्च नो वधु नमोग्नये। ओम ब्रह्माग्निभ्यां नमः। बन्ने जग्याए एक गंध पुष्प अर्पण करी देवुं। गंध पुष्पे समर्पयामि। अगरबत्तीना निमित्ते जोड़े राखशो अथवा वंदन करशो तो पण चालशे, अथवा प्रत्यक्ष अर्पण करशो तो पण चालशे। जेवी आपनी अनुकूलता होय प्रमाणे निर्णय लई। धूपम ओम भूर्भुवः स्वः ब्रह्माग्निभ्यां नमः। धूपमाग्रापयामि। दीपं दर्शयामि। नैवेद्यं पुरतः निधाय अग्निनारायणना बहाરના ભાગમાં અત્યારે નૈવેદ્ય પશ્ચિમમાં મૂકેલું હશે, પણ એ લઈને વાયવ્યમાં મૂકી દો। જ્યાં પ્રણીતા મૂકી હતી શરૂઆતમાં ત્યાં નૈવેદ્ય લઈ લો। मध्येपि गन्धपुष्पादीन् दद्यादग्निर्न संशयः। नैवेद्यं तु बहिर्मात्रं वायव्यामिति निश्चितम्। इति शुद्ध जलथी छंटकाव करी अने भगवानने भोग लगावी आपो। ओम प्राणाय स्वाहा, ओम अपानाय स्वाहा, ओम ध्यानाय स्वाहा, ओम उदानाय स्वाहा, ओम समानाय स्वाहा। मध्ये पानीयं समर्पयामि। ओम ब्रह्माग्निभ्यां नमः। उत्तरापोषाणमस्तप्रक्षालनम् मुखप्रक्षालनं नैवेद्यं ते आचमनीय जलं समर्पयामि। करोद्वर्धनार्थं गन्धं वानामिकाभ्यां गन्धं समर्पयामि। मुखवासार्थं भोगीफलताम्बूलादि समर्पयामि। थोड़ी वारमा बधी जग्याए आपणे पूर्ण पात्रनी दक्षिणा, अग्निनारायणनी दक्षिणा અને બ્રહ્માજીની એ બધું થોડીક વારની અંદર આપણે અર્પણ કરી રહ્યા છીએ। प्रार्थयेदोमग्ने ब्रह्मगर्भिणीक्वधरुणमस्यन्तरिक्षन्द्रिगुंह ब्रह्मवाणि द्राक्षद्रवाणि सजा तवन्यर्वदधामि